वक्रतुंड महाकाय सूर्यकोटी समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा. श्री गणपती अथर्वशीर्ष. ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वकुलब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतवच्मि सत्यवच्मि अवत्व माम अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचरम् अवशिष्यम् अवपश्चातात् अवपरस्तात् अवोत्तरादात् अवदक्षिणातात अवचोद्वातात अवधरतातात सर्वतमा पाहि पाहि समन्तां त्वं माण्डमस्त चिन्मयः त्वमनन्दमस्त ब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं तत्त्वजायते सर्वजगदिदं तत्त्वष्टति सर्वजगदिदं त्वया लयमेष्यति सर्वजगदिदं त्वया प्रत्यति त्वं भूमिरोकुलो निरोनभः त्वं चत्वारि वाक्पदानि त्वं गुणाय त्रितः त्वं देहाय त्रितः त्वं कालाय त्रितः त्वं मूलाधारी स्थितो नित्यं त्वं शक्तित्रात्मकः त्वायौविनोदयन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं चन्द्रमास्तव स्वरं ब्रह्मभुरभस्वरं गणादिपुरमूर्चाय वर्णादितदनन्तरम् अणुस्वरः परतरः अर्धेन्द्रसितं तारणरुद्धम् एतत्त्वमनुरूपं गकारः पुररूपम् अकारमुद्धरूपम् अनुस्वार शान्तरूपं बिन्दुरुत्तरूपं नादः सन्दनं सहित सन्धिः सैष गणेशविद्या गणकऋषिः निचुद्रगायत्री छन्दः गणपतिदेवता. ओम गणपते नमः. ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्. एकदन्तं चतुर्हस्तं पाशुकुशं धारिणं हृदं च वर्तं च बिभ्राणमूषकध्वजं रक्तलम्बोदरं शूर्पकर्णं रक्तवासं रक्तकुन्दिरिक्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमुचितम् आविर्भूतसृष्टियादि प्रकृते पुरुषात् परम् एव ध्याति नित्यं स योगियोगिनवरः. नमो व्रातपते नमो गणपते नमः प्रथमपते नमस्तस्तु लम्बोदराय एकदन्ताय शिवसुताय श्रीवरदमूर्ते नमो नमः. एतत् अथर्वध्याते स ब्रह्मव्यय कल्पते स सर्वतोसुखमेधते स सर्वविघ्नबाधते स पञ्चमहापापात् प्रमुच्यते. सायमध्याह्ने दिवसकृतं पापनाशयति प्रातर्ध्यानो रात्रिकृतं पापनाशयति सायप्रातः प्रयोजन अपाप भवति सर्वत्राध्यानो पविघ्नो भवति धर्मार्थकाममोक्षं च इदम् अथर्वशीर्षान् शिष्यान् देयं यो यदि मोह दास्यति स पापीया न भवति सहस्रावर्तनात् यं कामदिते तत्तमणे साधितेत्. अनेन गणपति भीष्मति स वाग्मी भवति चतुर्थ्यामणचपति स विद्यावान् भवति इतरवर्णकं ब्रह्मावरणं विद्यात् न बिभेति कदाचनेति. यो दुर्वाङ्कुरजाति स वैष्णव भवति यो लाजति स यशवान् भवति स मेधावान् भवति यो मोदकशस्त्रं यजति स वाञ्छितफलम् आप्नोति यः साजसमये विजयति स लभते स सर्वं लभते. अष्टब्राह्मणसमग्रहीत्वा सूर्यवर्चस् भवति सूर्यग्रहे महानद्या प्रतिनवासनतो वा जप्तसिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविध भवति य एवं वेदमिति पुरुषितम्. ओम भद्रं कर्णेभिः शृणुयाम देवा भद्रपश्चिमाक्षत्रः स्त्रीलिङ्गैस्तुष्टवा शस्त्रभिः देवशतं ददायुः. ओम स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्त्यासुर अरिष्टनेमिः स्वस्ति न बृहस्पतिः ददातु. ओम शान्ति शान्तिः.